कस्तूरी तिलकं ललाटफलके वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणम् सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावलिम् गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरम्। नमः सर्वेभ्यः। अद्यतनमङ्गलश्लोके पुनः कृष्णकरुणां श्रीकृष्णकरुणामृतस्य एव सप्तमे विभक्त्याः आस्वादने अत्यंत उपयोगी अस्ति। कस्तूरी तिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावलिं गोपस्त्री परिवेष्टितो विजयते परिवेष्टितः गोपालचूडामणिः। यदा पद्यानि स्तोत्रं वयं तु वदामः प्रतिदिनं, किन्तु यदा तस्य यदा स्तोत्र रटनं वा भवतु पठनं वा भवतु अर्थानुसन्धेन भवति, तदा अस्माकं नयनयोः पुरतः गोपालचूडामणिः एव आविर्भवति। तदा इतोपि सुखकर अनुभवः। अस्तु, इदानीं पुनः उदयनस्य सन्तापं पश्यामः। पूर्वम् उक्तवान्, घोषवतीम् उद्दिश्य सः कथयति कथम् अत्यन्त कष्टकर परिस्थितिं भवति, कष्टकर दशाम् अनुभूतवती। यतः नदीतीरे जले तृण गुल्म मध्ये सा पतिता आसीत्। एवं बहु कष्टं कथं वा अनुभूतवती इति सः अत्यन्त करुणया पृच्छति। झटिति सः, घोषवती तु प्राप्ता, किन्तु तस्याः स्वामिनी वासवदत्ता न प्राप्ता खलु इति पुनः कथं न स्मरसि ताम् इति पृच्छति। अत्र पुनः देहस्य विविधभागानाम् उल्लेखः अस्ति। तत्र एवं स्वीकरणीयं, घोषवत्याः वासवदत्तायाः अत्यन्त आत्मीयता आसीत्। अनन्तरं वाद्यम् इत्युक्ते अत्यन्त समीपे स्थापयित्वा तत् वादयामः। अतः एषः एतत् न स्मरति किं, तत् न स्मरति किम्, अत्यन्त किं अविनाभावसम्बन्धः भवति। तथा भूतवती वासवदत्ता, तां कथं वा त्यक्त्वा एकाकिनी अत्र आगतवती, अथवा सुखेषु दुःखेषु सर्वदा साङ्गत्यं दत्तवती, तस्याः स्मरणं कथं न करोषि त्वम् इति पृच्छति। श्रोणी समुद्वहन पार्श्वनिपीडितानि खेदस्तनान्तर सुखान्युपगूहितानि उद्दिश्य मां च विरहे परिदेवितानि वाद्यान्तरेषु कथितानि च सस्मितानि। श्रोणी समुद्वहन पार्श्वनिपीडितानि खेदस्तनान्तर सुखान्युपगूहितानि उद्दिश्य मां च विरहे परिदेवितानि वाद्यान्तरेषु कथितानि च सस्मितानि। एवमेव कथं how could you forget that unfortunate queen who treated you as who treated you with lot of affection. प्रथमम् आङ्ग्लभाषा अनुवादं पठामि. Hugged your sides as she carried you on her hip,
How could you, that means, how could you forget etat prati pade etat yojaniyam? How could you forget the hug on her side as she carried her on her sides? How could you forget the happy embrace you and her? How could you forget the happy embrace between you and her just during moments of fatigue? And how could you forget her plaints for me when she was parted from me? And how could you forget her chatter and her smiles in the intervals of the lute play? अत्र श्रोणी समुद्वहन पार्श्वनिपीडितानि अन्वयक्रमेण एव अस्ति खेदस्तनान्तरसुखान्युपगूहितानि विरहे विरहे मां परिदेवितानि माम् उद्दिश्य परिदेवितानि विरहे माम् उद्दिश्य परिदेवितानि वाद्यान्तरेषु सस्मितानि कथितानि च न स्मरसि इति योजनीयं तत्र प्रथमपदे किं देवी भवतीं पार्श्वे स्थापयति स्म the veena she used to carry it actually she used to place it on her lap अनन्तरं कदाचित् यदा अन्यत्र गन्तव्यं भवति तदा एवं सैड् she used to hold it to her sides तथा पार्श्वभागे स्थापयति स्म अनन्तरं बहुकालं यदा खेदस्तनान्तरसुखानि उपगूहितानि आलिङ्गितानि पार्श्वे देहस्य पार्श्वभागे निपीडितानि you have rubbed her sides इत्युक्ते you have enjoyed that soft touch of her body अनन्तरं खेदस्तनान्तरसुखानि उपगूहितानि खेदः is the tiredness when she was tired of playing then between her vakshoja that chest upagohitani she used to hold it close to her chest and embrace you and माम् उद्दिश्य विरहे परिदेवितानि यदा मया वियोगं प्राप्तवती यदा अहं तस्याः पुरतः न आसम् तदा सा विरहे किमपि उक्तवती तदपि भवती श्रुतवती वाद्यान्तरेषु कथितानि सस्मितानि यदा उदयनः विविध चमत्कारं प्रदर्शयति स्म वादनसमये वाद्यान्तरेषु अथवा मध्ये मध्ये यदा किमपि अद्भुतं कृतवान् तदा सस्मितानि कथितानि तस्य विषये अत्यन्तप्रशंसापूर्वकवचनानि कथितानि तत्सर्वं न स्मरसि किम् इति पृच्छति अत्र तात्पर्यम् एवमेव वासवदत्तया सह अत्यन्तसुखक्षणानि तथैव सुखक्षणानि एव अनुभूतानि तत् कथं वा विस्मरसि त्वम् इति पृच्छति तत् श्रुत्वा विदूषकः अलमिदानीं भवान् अतिमात्रं सन्तप्य तस्य किञ्चिदेवं भवति कियत्कालपर्यन्तम् एषः एवमेव पूर्वमपि सन्तापः अनन्तरं विवाहः जातः तदानीमपि कदाचित् मध्ये मध्ये स्वप्नप्रसङ्गः इदानीं किञ्चित् सर्वं पुनः यथा पूर्वम् आसीत् तथा जायमानमस्ति पुनः घोषवतीं प्राप्य एवं सन्तापं करोति अतः सः किञ्चित् स्नेहभावेन तर्जयति अलमिदानीं भवान् अतिमात्रं सन्तप्य इत्युक्ते एक्सेसिव् सारो अत्यन्त अधिकसन्तापेन अलम् तदा राजा वदति मामैवं मा एवं तथा न वद यतः मम सन्तापस्य कारणं किम् इति सः वदति चिरप्रसुप्तः कामो मे वीणया प्रतिबोधितः तां तु देवीं न पश्यामि यस्या घोषवती प्रिया सः वदति चिरप्रसुप्तः कामः मे वीणया प्रतिबोधितः तां तु देवीं न पश्यामि यस्याः घोषवती प्रिया My passion
it was dormant, long dormant, is reawakened by this veena or lute. But I see not the queen to whom Ghoshavati was dear. एषः कारणं किमर्थम् अहम् एवं सन्तापम् अनुभवामि इति वदति. चिरप्रसुप्तः इत्युक्ते बहुकाल पर्यन्तं मनसि एव स्थापितः मम कामः, मम अभिलाषः वीणया घोषवत्या प्रतिबोधितः. मम याः भावनाः वासवदत्ता विषये आसन् ताः इदानीम् उद्बोधिताः, बहिरानीताः. यस्याः घोषवती प्रिया, यस्याः वासवदत्तायाः घोषवती नाम वीणा प्रिया अत्यन्त अभीष्टा, तां देवीं न पश्यामि, ताम् इदानीं न विलोकयामि, केवलं घोषवतीं पश्यामि खलु इति सन्तापं करोमि इति वदति. वसन्तक शिल्पिजनसकाशात् नवयोगां घोषवतीं कृत्वा शीघ्रमानय. एषः उदयनः अनन्तरं कथमपि सान्त्वनं आत्मानं सान्त्वयित्वा वसन्तकं पुनः वदति, यतः एषा बहुकालपर्यन्तं तत्र जले कुत्र पुनः धूल्यावृता अस्ति, अतः शिल्पिजनसकाशात्, शिल्पिनः इत्युक्ते ये वाद्य तत् कार्यं कुर्वन्ति, ते कुशलकार्यं ये कुर्वन्ति तेषां सकाशात् नीत्वा, तेषां समीपं घोषवतीं नीत्वा नवयोगां घोषवतीं कृत्वा. नवयोगाम् इत्युक्ते पुनः तस्याः यदा नूतन एतत् सर्वम् एकवारं तस्याः पुनरुज्जीवनं कारयित्वा शीघ्रम् आनय इति तं प्रेषयति. विदूषकः यद्भवान् आज्ञापयति इति वीणां गृहीत्वा निष्क्रान्तः. तदा तस्मिन् समये प्रतिहारी प्रविशति. जयतु भर्ता, एषा खलु महासेनस्य सकाशात् रैभ्यसगोत्रः काञ्चुकीयो देव्याङ्गारवत्या प्रेषितार्या वसुन्धरा नाम वासवदत्ता धात्री च प्रतिहारम् उपस्थितौ. जयतु भर्ता. भटाः ये केपि महाराजस्य दर्शनार्थम् आगच्छन्ति, प्रथमं जयघोषेण एव प्रवेशः. अनन्तरं सा एवं वदति, वार्तां श्रावयति, एषा खलु महासेनस्य सकाशात् रैभ्यसगोत्रः काञ्चुकीयः. पूर्वमेव उक्तवती, सः स्वस्य नाम्ना सह एव गोत्रमपि सः स्थापितवान् अस्ति. रैभ्यसगोत्रः काञ्चुकीयः, देव्या अंगारवत्या प्रेषिता आर्या वसुन्धरा. तस्याः धात्री, वासवदत्तायाः धात्री वसुन्धरा नाम सा अंगारवत्या प्रेषिता अस्ति. अनन्तरं महासेनस्य सकाशात् काञ्चुकीयः प्रेषितः अस्ति च प्रतिहारम् उपस्थितौ. इदानीं ते द्वारसमीपे, द्वारे स्थितौ इति सा वदति. सः झटिति राजा तेन हि पद्मावती तावदाहूयताम्. तस्य look at his the greatness or the efficacy. पुनः पुनः वदामि, अस्मिन् नाटके सर्वाणि पात्राणि अत्यन्त संस्कारयुतानि. अत्र तेन हि पद्मावती तावदाहूयताम् इति सः वदति, प्रतिहारीम् आदिशति. तस्य कारणं किं स्यात्? इदमिदानीं विवाहः सम्पन्नः, महाराजस्य चिन्तनं इति मन्ये. तत्र भासः कुत्रचित् न वदति. न, the lines they themselves speak how कदाचित् गृहेपि किं भवति, पतिः किमपि निर्धारं स्वीकरोति, पत्नीं न वदति एव. अनन्तरं सा क्रुद्धा भवति. किन्तु एषः राजा अत्यन्तचतुरः. सः
जानाति इदानीं काञ्चुकीयः आगतः अस्ति, वासवदत्तायाः धात्री अपि आगतवती अस्ति। कुतः आगतवन्तौ? चण्डमहासेन वासवदत्तायाः पित्रा प्रेषितौ द्वावपि। अतः इदानीं प्रायः तत्र द्वितीयविवाहस्य वार्ता उज्जयिन्यां सर्वे जानीयुः। अतः प्रायः सः कमपि प्रेषितवान् अस्ति। किमर्थं तत्र किं गोपनीयं, तत्र रहस्यं किमपि नास्ति। तथा करोमि चेत् पुनः इतोपि कष्टमेव भवति इति चिन्तयित्वा सः यत्किमपि भवतु, पद्मावती मया सह अत्र उपस्थिता भवतु इति चिन्तयित्वा आदिशति प्रतिहारी। यद्भर्ता आज्ञापयति स गच्छति, सा निष्क्रान्ता। राजा चिन्तयति स्वगतम् एतत्। किन्नु खलु शीघ्रम् इदानीम् अयं वृत्तान्तो महासेनेन विदितः? तस्य बहु अपराधी भावना अस्ति। प्रथमं कारणं तु विवाहसमये मातापितरौ अनुक्त्वा ततः पलायनं कृतवन्तौ, पद्मावती वासवदत्ता तथा उदयनः। अनन्तरं तत् विवाहानन्तरं राजा सन्देशं प्रेषितवान्, अस्तु सर्वं इदानीं भवान् अपि मम पुत्र समानः एव इति। तत् कथमपि सा यद्यपि अहितकर वार्ता एवं किन्तु महासेनः इच्छति स्म, उदयनमेव जामातरम् इच्छति स्म। अनन्तरम् अतः तद्विषये अधिक एतद् चर्चा किमपि न भवति। किन्तु तथा आनीतां वासवदत्तां, तथा आनीतायाः वासवदत्तायाः रक्षणं मया न कृतम्। कथं बहु अनर्थः जातः, कथं मुखं दर्शयामि इति तस्य मनसि तादृशी अपराधी भावना अस्ति। यतः प्रियपुत्री सा, सर्वगुणसम्पन्ना सर्वम् अस्ति। अनन्तरम् एवं सर्वम् आनीयतां पत्नीत्वेन आनीय तस्याः रक्षणे अहं विफलः जातः खलु। इदानीं सः श्वशुरः किं वा इदानीं द्वितीयविवाहः अपि सम्पन्नः, किं वा सः चिन्तयति, किं सन्देशं प्रेषितवान् स्यात्, बहुविध प्रश्नाः सन्ति तस्य मनसि। किं नु खलु शीघ्रम् इदानीम् अयं वृत्तान्तः महासेनेन विदितः। अयं वृत्तान्तः इत्युक्ते पद्मावत्या सह महाराजस्य विवाहः, पद्मावती विषयकः वृत्तान्तः महासेनेन विदितः। तत्र सर्वैः प्राप्तः, उज्जयिन्यां महाराजेनापि ज्ञातः वा इति आश्चर्यम् अनुभवति। ततः प्रविशति पद्मावती प्रतिहारी च। या गतवती ताम् आनेतुं सा आगच्छति, पद्मावती अपि आगच्छति। एतु भर्तृदायिका एवं मार्गं दर्शयति। एतु इत्युक्ते आगच्छतु। जयतु आर्यपुत्रः, सन्धिः अत्र सर्वत्र एतु अत्र जयतु आर्यपुत्रः, जयत्वार्यपुत्रः। राजा वदति, पद्मावती किं श्रुतं? महासेनस्य सकाशात् रैभ्यः सगोत्रः काञ्चुकीयः प्राप्तः। तत्र भवत्या चाङ्गारवत्या प्रेषितार्या वसुन्धरा नाम वासवदत्ता धात्री च प्रतिहारम् उपस्थिताविति। इदानीम् एवमस्ति, तयोः प्रवेशः इतोपि नास्ति। अतः एषः पद्मावतीं पूर्वमेव तस्याः किमर्थं वार्तां प्रेषितवान् आगन्तुम् इति, तयोः आगमनात् पूर्वमेव किमर्थं भवतीम् अत्र आनायितवान् इति वदति। पद्मावती किं श्रुतं, किं जानाति भवती? महासेनस्य किमर्थम् एवं महासेनस्य सकाशात् काञ्चुकीयः अंगारवत्या वसुन्धरा? तद् इत्युक्ते तत्र कारणमस्ति।
उभावपि महासेनः अंगारवती पृथक् पृथक् तेषां जनं प्रेषितवन्तौ इति. Both have come from Ujjaini, not that one doesn't know the other's arrival, but one has been sent by Mahasena and Vasavadatta's nurse has been sent by Angaravati, her ladyship. Mahasenasya sakashat Raibyasa gotraha Kanchukiyah praptaha Tatra Bhavatya. We are using this her ladyship. Angaravatya cha Angaravatya Preshita Arya Vasundhara Nama Vasavadatta Dhatri cha Pratiharam Upasthitau iti Sandhihi atra Upasthitaviti. Tat Shrutva Padmavati Chintayati Aryaputra Priyam me Jnatikulasya Kushalavrittantam Shrotum. तस्याः पुनः बहु अत्यन्त ज्ञातिकुल इत्युक्ते सम्बन्धिनः इदानीं वासवदत्ता आर्य भवतः प्रियपत्नी मम ज्येष्ठ अग्रजा इव अस्ति अतः तस्याः सम्बन्धिनः मम सम्बन्धिनः एव ज्ञातिकुलस्य कुशलवृत्तान्तं श्रोतुं सा किमपि तथा आश्चर्यं न अनुभवति किन्तु तस्याः महान् सन्तोषः तान् द्रष्टुम् अत्यन्त प्रियवार्ता एषा यतः मम सम्बन्धिनः आगताः तदा राजा वदति अनुरूपमेतद् भवत्या अभिहितम् भवती तु अत्यन्त सत्कुलप्रसूता तदनुगुणमेव भवती अभिजाता तदनुगुणमेव अभिहितम् इत्युक्ते कथितम् अत्यन्त योग्यमेव उक्तम् पद्मावती आस्यताम् इत्युक्ते उपविश्यताम् किम् इदानीं न आस्यते प्रायः सा किञ्चित् सङ्कोचम् अनुभवति तत्र उपवेष्टुम् अतः सः पृच्छति किम् इदानीं न उपविशति आर्यपुत्र किं मया सहोपविष्टय एतं जनं प्रेक्षिष्यते स पृच्छति इदानीं यदा राज्ञा सह सा उपविशति प्रायः तस्याः मनसि ते इदानीं पुत्र्याः मरणविषये दुःखिताः सन्ति उज्जयिनी जनाः ये अत्र आगतौ स्तः तौ एतत् दृष्ट्वा किम् उदयनस्य एतदेव वा प्रीतिः किं सा प्रथमपत्नी मृता द्वितीयपत्नी पुनः पत्नीं विवाहं कृत्वा इदानीं पुनः सुखी पुनः एवं दाम्पत्यजीवने सर्वं तां विस्मृत्य एवम् अस्ति इति चिन्तयेयुः इति पद्मावत्याः मनसि अतः सा पृच्छति किं मया सह उपविष्ट एतं जनं प्रेक्षिष्यते अहं भवता सह उपविशामि एवं सहोपविष्ट मया सह उपविष्टः एव एतं जनं प्रेक्षिष्यते यू वांट टू meet those people while I am sitting next to you कोऽत्र दोषः सः पृच्छति किं दोषः कुत्र अहं किमपि तथा कुकार्यम् अथवा अकार्यम् अनर्थं न कृतवान् खलु तत्र दोषः इत्युक्ते अनौचित्यं किमपि नास्ति इति सः वदति तदा सा पृच्छति आर्यपुत्रस्य अपरः परिग्रहः इति उदासीनमिव भवति आर्यपुत्रस्य इत्युक्ते उदयनस्य अपरः परिग्रहः इत्युक्ते पत्नीत्वेन या स्वीकृता अपरः द्वितीयः विवाहः इति उदासीनमिव भवति उदासीन इत्युक्ते तत्र तेषां प्रायः एषा अत्यन्त सुखकरी वार्ता न स्यात् probably they may not like this sight or they may not take it in the right sense प्रायः उदासीना इति प्रायः ते
तेभ्यः ते न रोचते तथापि भवति। कलत्रदर्शनार्हं जनं कलत्रदर्शनात् परिहरति इति बहुदोषम् उत्पादयति, तस्मात् हास्यताम्। वेरि वेरि प्राक्टिकल् राजा अस्ति। कलत्रदर्शनार्हं जनं पश्यतु, तस्य मनसि कियान् गौरवभावः अस्ति वासवदत्ता विषयकजने। इदानीं यद्यपि सः काञ्चुकीयः धात्री, तथापि उज्जयिन्याः प्रजाः उज्जयिन्या आगतौ कलत्रदर्शनार्हं जनं। कलत्रम् इत्युक्ते पत्नी। इदानीं भवती तु मम द्वितीयपत्नी, भवती दर्शनार्हा, सर्वैः दर्शितुं योग्या, अर्हा, तादृशं जनं। ते तु मम सम्बन्धिनः एव। भार्यादर्शनयोग्यं जनं कलत्रदर्शनात् परिहरति इति। यदि भवती मया सह इदानीं न उपविशति, कुत्रापि अन्तःपुरे एव भवति, तदा तद् इतोपि बहुदोषम् उत्पादयति। ते अन्यत् किमपि चिन्तयेयुः। किमर्थं तस्य अवसरम् अथवा अवकाशं दद्मः? तस्मात् हास्यताम्। If Padmavati is not in the scene, this news has already spread that Udayana has married Padmavati. Now, usually the king is accompanied by his wife when situations like this arise. Otherwise, mantralochana samaye tu maharagni tatra na bhavati. Kintu on other days usually that was the custom. Now, if Padmavati is not in the scene, they might think something else, and this is nothing to hide. So if you are not, if you are kept away from them, then that will give rise to some more doubts, and that will be, I don't want that to happen. Evam tasya abhiprayah. Padmavati यदा आर्यपुत्र आज्ञापयति, यथा महाराजः वदति तदा अङ्गीकरोति, सा आज्ञां पालयति। उपविश्य आर्यपुत्र तातो वाम्बा वा किन्नु खलु भणिष्यतीति अत्याविघ्नेव संवृत्ता। आविघ्ना एव, आविघ्ना इत्युक्ते भीता इति। आर्यपुत्र तस्याः पश्यतु, सा तु इतोपि तथा एतादृशविषये अनुभवी नास्ति। तातः अथवा अम्बा, पुनः तस्याः सम्बोधनं पश्यन्तु, सा महासेनमपि तातः इत्येव तस्य विषये वदति। अम्बा यथा अप्पा अम्मा, ते तु तस्याः सम्बन्धिन्यौ एव न, तथापि तस्याः संस्कारः तातः अथवा अम्बा वा किन्नु खलु भणिष्यति, ते मम विषये किं वा चिन्तयन्ति, किं वार्ता का स्यात्, मम विषये कः सन्देशः स्यात् इति आविघ्ना इव संवृत्ता। आविघ्ना इत्युक्ते भीता। मम मनसि तु अत्यन्त भीतिः अस्ति, ते मम विषये किं वा चिन्तयेयुः अथवा कां वार्तां प्रेषितवन्तः इति। पद्मावती एवमेतत् सः तस्य कारणं वदति। एवमेतत्, इट्स् लैक् दिस्। किं वक्ष्यतीति हृदयं परिशङ्कितं मे, कन्या मयाप्यपहृता न च रक्षिता सा, भाग्यैश्चलैर्महदवाप्तगुणोपघातः, पुत्रः पितुर्जनितरोष इवास्मि भीतः। एषः अत्र एवमेतत् इति तस्य एतत् भवत्याः भीतिकारणं किमपि नास्ति, अपि तु अहं भीतः अस्मि, यतः अहमेव तादृशं कार्यं कृतवान् अस्मि इति। इट् इस् दस् आर् इट् इस् लैक् दिस् एवं वदति। किं वक्ष्यतीति हृदयं परिशङ्कितं मे,
कन्या मयाप्यपहृता न च रक्षिता सा भाग्यैश्चलैर्महदवाप्तगुणोपघातः पुत्रः पितुर्जनितरोष इवास्मि भीतः। सः प्रथमम् अन्वयं वदामि। किं वक्ष्यति इति मे हृदयं परिशङ्कितम्। मया कन्या अपहृता अपि सा न रक्षिता। चलैः भाग्यैः महदवाप्तगुणोपघातः पितुः जनितरोषः पुत्रः इव भीतः अस्मि। My heart misgives me as to what he will say. I carried away his daughter, and I have failed to guard her. Fickle fortune has brought about the obliteration of the merit I had acquired. Like a son that has roused the ire of his father, I feel afraid. अर्थं संस्कृतभाषया पश्यामः। किं वक्ष्यति, किं कथयिष्यति महासेनः तातः अथवा अंगारवती इति अस्मिन् विषये मम इत्युक्ते सः उदयनः वदन् अस्ति। मम हृदयं परिशङ्कितं। मम हृदये मम मनसि शङ्का अस्ति अथवा भीतिः अस्ति। परिशङ्का इत्युक्ते अत्र सः किं कथयति इति तद् चिन्तयित्वा मम भीतिः अस्ति। यतः मया, सः उदयनः वदति, कन्या अपहृता। महासेनस्य कुमारी, राजकुमारी वासवदत्ता अपहृता, बलात् स्ववशीकृता। बलात् इत्युक्ते महाराजः स्वयं किमपि स्वयंवरं वा किमपि योजनं कृत्वा योजयित्वा तथा न दत्तवान्, कन्यादानं न दत्तवान्, स्वयमेव अपहृतवान्। अतः अनन्तरं तथा कृत्वा तां वासवदत्तां कृत्वा कन्या मया अपहृता, पुनः न रक्षिता, सा न रक्षिता। यद्मया करणीयम् आसीत्, एकं प्रथम अपराधं तु कन्यायाः अपहरणं, पुनः तस्याः रक्षणे वैफल्यम्, एतदपि मया कृतम्। चलैः भाग्यैः, चलम् इत्युक्ते यत् चञ्चल, चलैः भाग्यैः अदृष्टैः महदवाप्तगुणोपघातः। एवं तस्य आशयः, मम आचरणं सदाचारविरुद्धाचरणम् अहं कृतवान् अस्मि। अनन्तरं चलैः भाग्यैः महदवाप्तगुणोपघातः इत्युक्ते एकं तु राज्यनाशः, नष्टराज्यः अहम् अभवम्। अनन्तरम् एवम् एतैः कारणैः महदवाप्तगुणोपघातः, मया बहु विनाशकरगुणाः प्राप्ताः। एवं सर्वं कृत्वा तादृशः अहं पितुः जनितरोषः, भीतः पितुः जनितरोषः पुत्रः इव अस्मि। बहु अपराधं कृत्वा पुत्रः यथा पितुः सकाशे अत्यन्तभीतः तिष्ठति, मम स्थितिः अपि तादृशी अस्ति। एवं बहु अपराधान् कृतवान्, मया बहवः अपराधाः कृताः। कन्यायाः अपहरणं, तस्याः न रक्षणम्, इदानीम् अथवा तस्याः नाशः, मृत्युः, अनन्तरं राज्यमपि नष्टवान् अहम्। एवं क्रमशः एकैकमपि दोषं कुर्वन्नेव अस्मि। अतः एवम् अत्यन्त मम विषये सः पिता महासेनः अत्यन्त रुष्टः, क्रुद्धः स्यात्। अतः तस्य पुरतः अहं पुत्रः तं वा
तस्य सम्मुखं भवामि इति मम मनसि भीतिः अस्ति इति वदति। पद्मावती तं सान्त्वयति। न किं शक्यं रक्षितुं प्राप्तकाले। प्राप्तकाले इत्युक्ते किमपि असहाय परिस्थितिः, देर् इस् no way to help anything when the time is not proper. When किं शक्यं रक्षितुं प्राप्तकाले। एवं घटनाः स्वयं घटिताः। तत्र भवान् किमर्थं दोषं कृतवान् इति चिन्तयति इति तस्याः आशयः। प्रतिहारी। एषः काञ्चकीयो धात्री च प्रतिहारम् उपस्थितौ। पुनः सा स्मारयति, यतः अत्र तु एतयोः मध्ये वार्तालापः भवति स्म। सा पुनः वदति तत्र काञ्चकीयः, अथवा यदा पद्मावती अन्तः प्रविष्टवती, सा किञ्चित् दूरे स्थितवती स्यात्। अनन्तरं सा पुनः स्मारयति राजानं, शीघ्रं प्रवेश्यता। इदानीं एतत् सर्वं किञ्चित् पद्मावत्या सह उक्त्वा तस्याः अपि मनसि या शङ्का अथवा भीतिः आसीत्, किञ्चित् सः समाधानं प्राप्य अस्तु शीघ्रं प्रवेश्यताम् इति वदति। यद्भर्ता आज्ञापयति, सा पुनः तस्याः सा एव निष्क्रान्ता। इदानीं ततः प्रविशति काञ्चकीयः, धात्री, प्रतिहारी च। काञ्चकीयः, भोः, सम्बन्धिराज्यमिदमेत्य महान् प्रहर्षः, स्मृत्वा पुनर्नृपसुतानिधनं विषादः, किं नाम दैव भवता न कृतं यदि स्यात्, राज्यं परैरपहृतं कुशलं च देव्याः। सम्बन्धिराज्यमिदमेत्य महान् प्रहर्षः, स्मृत्वा पुनर्नृपसुतानिधनं निधनं विषादः, किं नाम दैव भवता न कृतं यदि स्यात्, राज्यं परैरपहृतं कुशलं च देव्याः। सः काञ्चकीयः वदति, great is my joy on coming to this allied kingdom, but when I recall the loss of the princess, sorrow overtakes me. O fate, could you not have been content to have robbed him of his kingdom by enemies and spared the life of the queen? तत्र किञ्चित् प्रायः काश्चन सूचनाः सन्ति, तद् उक्त्वा अनन्तरं पुनः पश्यामः। I think a mail has been sent to all of you. As you are all aware of the assignments, usually at the end of the course end assignments, we have in two types. One is descriptive, the other will be multiple choice questions. Actually, नाटकस्य विकल्पयुतप्रश्नाः, it's very difficult. For you it is very easy because the 4 options itself, but they have to be such that you should not it should not appear silly. That is different. The course end as a first set of assignment has been given to you. Probably you have must have got the mail. Those, if you have not checked, you can go to your course page, the dashboard and contents. In that, if you open that, you will get that this thing. Two topics have been given. यत्र भवतः किं नाटकं तु भवन्तः प्रतिदिनं प्रतिकक्षाम् अनुभवन्ति एव, किन्तु तद्विषये किञ्चित् लेखनमपि अपेक्ष्यते। अतः तद् सर्वे तत् किञ्चित् तद् दृष्ट्वा पुनः तस्य समयावकाशः अस्ति। तथा there is nothing to get scared. It is not an exam actually. You have enjoyed the classes, and you are all very learned audience. Students, if students are attending this webinar, for them that will help to get the credits. For that you have to, that's a compulsory this thing.
So you have to answer the questions, and later the second set of assessment will be later after this webinar is complete, then that will be done. Angaravati is Vasavadatta's mother. Angaravati ka, I told. Raibhyasa Gotraha, that is one clan. अहमपि तत्र केवलं नाम अस्ति तथा रैभ्यसगोत्रः इति तावदेव। तद्विषये अधिकम् अहमपि न जानामि। प्रायः सापि यदा काश्यप कौशिक तथा अस्ति तदपि स्यात्। भारती भारती नमस्ते भगिनी। नमस्ते। किञ्चित् उच्चैः वदतु भगिनी। श्रूयते वा? हा, श्रूयते। Should we answer it in Sanskrit or in English, those two projects? You can answer in English or Samskrita. संस्कृतभाषया यतः बहवः अत्र ये आगच्छन्ति संस्कृतभाषाम् अधीतवन्तः, अतः संस्कृतभाषायाम् एव लिखन्तु। यदि न शक्यते आङ्ग्लभाषया लिखन्तु। अस्तु। कंपल्सरी एवम् इति वक्तुं न इच्छामि। संस्कृतभाषया लिखन्ति चेत् महान् सन्तोषः, आङ्ग्लभाषया लिखन्ति चेदपि सन्तोषः। प्रयत्नं तु करोमि। न प्रयत्नः विधेयः, यतः this is the best opportunity, and first of all of you, majority of you have attended so many webinars. First is you can all write. I'm very confident. Even otherwise, you are learning this language सरलभाषया यत्किञ्चित् मनसि स्फुरति तत् वाक्यरूपेण प्रथमम् एकत्र लिखतु, अनन्तरं पुनः पठित्वा दोषाः सन्ति चेत् तत् निवारयित्वा परिष्कारं कृत्वा अनन्तरं प्रेषयन्तु। भीतिः अथवा अङ्कविषये चिन्ता कृपया तथा न चिन्तयन्तु, यतः I always in all my webinars I tell मार्क्सवादी तथा न भवन्तु। You enjoy the course, and whatever you have been how you have benefited, or your thought process will be going on along with my teaching. So that might be a better version also. So you can put all those, if it is a characterization of Vasavadatta or whatever it is, depending on the question, you can bring out all your thoughts there. So that will be a very good process. अतः संस्कृतभाषया भवति चेत् उत्तमं, तथा नास्ति चेदपि चिन्ता नास्ति। मध्ये मध्ये it can be a combination of संस्कृतम् and आङ्ग्लभाषा, तथापि शक्यते। तथा एवमेव इति वक्तुं न इच्छामि। अस्तु, नमो नमः महोदय। ज्ञातिकुलस्य इत्युक्ते? ज्ञाति इत्युक्ते सम्बन्धिनः। ते इदानीं ये आगताः ते मम सम्बन्धिनः अपि इति पद्मावती वदति। सा जानाति वासवदत्तायाः पित्रा प्रेषितः, मात्रा प्रेषिता इति, तथापि तेषां सम्बोधनं ज्ञातिकुल इति, मै रिलेटिव्स् इति वदति। तस्याः that shows her greatness, तावदेव। भगिनी, भवत्याः मातृभाषा का भगिनी? पूर्णिमा भगिनी? मराठी। मराठी भाषायामपि संस्कृतपदानि बहूनि सन्ति खलु? अस्ति, सन्ति सन्ति। Why Udayana wants Padmavati to stay there when they are arriving? Yeah, Padmavati is his wife. He doesn't want to hide any. He is a Dhirodakta Nayaka. He is not a coward, and he has not done anything wrong. If Vasavadatta were to be alive, if he had married, then maybe he would not have, he would have some, even then Rajano Bahuvallabhaha, there are many reasons why the kings marry many times is there.
But still, our Udayana here is not like that. He is very, he loves Vasavadatta, and if she were to be alive, he would not have married again. But now, as Vasavadatta is not there, we know, but others do not know that Vasavadatta is alive. When she is not alive, he has every right to marry again. He is also handsome, young, and all that. And as he has married her, why should he hide that from anybody? Be it Vasavadatta's parents or anybody else. He is straightforward. He doesn't want to hide something and then make more, create more problems. Clear. ಧನ್ಯವಾದ. Purnima? Bhagini, in Ah. continuation to last class, Ah. we had doubt how nobody recognized Vasavadatta. Hmm. So what happened to this Yogandarayana and that other minister? They will be there, no? And even Vasavadatta will know. Yogandarayana is also dead now. Only Rumanvan is there. Oh, Rumanvan is acting as if he doesn't know. And moreover, again I told, Padmavati, Vasavadatta is in Padmavati's Antapura. She will not be roaming freely in the city of Vatsadesha. I know. And moreover, it is not a very long time that all these things have happened. So he has won the kingdom. He got back the kingdom. Some he is trying to settle down. By then this has happened, and Vasavadatta is in her Antapura and in Padmavati's Antapura. Without any much attention by anybody. And the other day I told, she is surrounded by the ladies, the chetis, who are familiar to Padmavati. So she need not, maybe when she is inside, she need not have that gungat, that avaguntanam vinasa vyavaharam kartum shakyate. All of you, I think you are much more ahead of my thing in your thoughts. What happens No, to that's because you know Vasavadatta? that's because you know the story fully. We don't know the story. That's why all these doubts come up. No, very good. It's very natural. But Padmavati's attendant, she has from her hometown they have come. So no new this thing is allowed inside. Then how See, will Padmavati you come to know can when imagine. Vasavadatta's husband will come back? Huh? Padmavati, when will she find out this Vasavadatta's husband who has gone somewhere hasn't come back? No. She is not worried about Vasavadatta's husband. Her job is, her duty is till her brother comes and takes her back. Till then, she has to guard Vasavadatta. That is her duty. She is doing it promptly without any giving rise to any this thing. And by this time, both have become What very good happens at the friends. end? I do not know. This is like give some thrilling book, some suspense book to somebody, and while handing over the book, you tell who the murderer is, which will be told at the end, last page. The whole suspense is gone. No. Kim bhavati, kim bhavishyati, Vasavadatta, Yogandarayana punah agachati va, वासवदत्तायाः निजस्वरूपस्य एवं तद् अन्तर्पटम् अथवा यवनिका अपसारिता वा पश्यामः किम् इति, अथवा एवमेव सा पद्मावत्या सह तत्रैव अन्तःपुरे अवगुण्ठने वित् पर्दा सह वसति वा पश्यामः. I advise you not to read it further because you cannot enjoy. When you know everything, it will be just those lines. Yeah. If you do not know, then you can enjoy. Yeah, correct. Astu. Chitra Bhagini. Namaste, Bhagini. Namaste. My doubt is, atra technicality. I get.
when you start telling, my doubt means then I get scared. Oh, no, okay. No, no, please don't worry, Bhagini. This thing, I wanted to know what should we write when we are asked the technicalities of Bhasa's this thing. So just give us some clue. So what should we अस्तु write? पश्यतु न शृणोतु भाषा through Vasavadatta you are introduced to Bhasa through Vasavadatta, right? So how he has characterized, it need not be only Vasavadatta, each character how Bhasa has portrayed, and you can even Bhasa is the first dramatist, isn't it? Even much earlier yes. to Kalidasa. Kalidasa, How he yes. has influenced other poets. And you are free to express. It is not that it need not be whatever you feel, whatever you have seen, the greatness of Bhasa in Swapna Vasavadatta, keeping this as one main this thing, because we are not discussing about other plays. Keeping Swapna Vasavadatta as his masterpiece, how he has, see, first is no negative characters in this drama, but still many times we think there should be some villain to bring a twist in the story. Always it is the common opinion, isn't it? Yes. If the hero or heroine has to suffer, some villain should cause problem, some external element. But here everybody is so good. But still there are so many twists and turns, and even about the technical terms in drama, even that you can bring out. How a drama how a drama entertains all sorts of people. You can talk about the language also, a mixture of Sanskrit and Prakrit. So all this you can. Okay. You just So is there beautify any? it with your. They say it is for 15 marks, but they don't give how big it can be. For example, how many words, or is it unlimited? It is up to our this thing, wish. Astu Bhagini, for example, you go to a hotel and there the meal says unlimited. How much can you eat? So till my this thing Yes, is only according to your capacity. The same thing here. Why do you write 2 pages? I will read. Don't worry. Okay, Bhagini. Dhanyavadah. Dhanyavadah, Bhagini. Rama Mahodaya, anything more to tell, Mahodaya? Some of you, when you come, I'll be hoping that some new this thing will be told. पद्मावती पृच्छति न किं शक्यं रक्षितुं प्राप्तकाले इति तत्र उत्तरं नास्ति राज्ञः पक्षे किं वदति सः पद्मावती न किं शक्यं रक्षितुं प्राप्तकाले इति पृच्छति सत्यं राजा उत्तरं न ददाति तत्र यतः तस्य हस्ते नास्ति न मम observation va yes Bhasa must have a reason why he did not give an answer from the Raja. Yes. This is a beautiful drama technique. That is, some questions must be left unanswered. Yeah. So that many are like that here. Whatever Raja would have given as an answer, we can each one of us can imagine what could be that answer. Yes. I think that is Bhasa's Vaishishtya. Even Padmavati did not come to that Samudra Griha. Bhasa has not told the reason. You can imagine whatever you want. That's what I mean. It's a very good drama technique. Yeah. That's what I mean. Yeah, very. That is why there are so many reasons why this Swapna Vasavadatta has been a masterpiece. Even after Vijnana Shakuntalam of Kalidasa, in no way this Swapna Vasavadatta is, it lacks any, be it technicality of drama or just as Shravya Kavya, even if you read, your imagination, it can
it can take you to so many thoughts. Nice Satyam. this thing. Satyam. Shankari. Oh, agata Shankari. Vadatu bhagini. श्रूयते वा? श्रूयते. इदानीं महोदयस्य किं रक्षितुं तत् प्रश्नः एवमस्ति किल, प्राप्तकाले रक्षितुं शक्यं वा इति, इत्युक्ते यदि कस्य समयः आगतः तेन गन्तव्यमेव किल, सत्यं, तत्र रक्षणं कर्तुं केनापि न शक्यते। सः प्रश्नः नास्ति, तद् अहं चिन्तयामि सः तु नित्य महोदयः तत्र प्रश्नार्थकचिह्नः अस्ति खलु। न अवगतवती, महोदयस्य एतत् टेक्निक् इति विषयम् अवगतवती, किन्तु सः प्रश्नः उत्तर आकाङ्क्षा नास्ति तत्र इति। पुनः मया कदाचित् एवमपि भवति, किं कर्तुं शक्यते इति यदा वदामः, सः प्रश्नः अपि अस्ति, उत्तरमपि अस्ति। किमपि कर्तुं न शक्यते इति उत्तरं भवति, अथवा यदि तस्य उत्तरं नास्ति, एतत्तु नित्यसत्यं किल, नित्यसत्यं किल, रक्षयितुं न शक्यते एव। प्राप्तकाले यद् नष्टं भवति तद् भवत्येव, यद् भवति तद् भवत्येव किल। सत्यम्। अतः प्रश्नः अपि स एव, उत्तरमपि तदेव। पुनः मया सम्यक् श्रुतं वा इति न जाने, रैग्वर् वा रैभ्य वा इति। रैभ्य। अस्तु, रैग्वर् चेत् कश्चन अस्ति, उपनिषत् कथायाम् अस्ति। रैक्वा अनन्तरं कस्यचित् सम्भाषणम् इति अस्ति। अत्यन्तं रोगिष्ठः। आम् भगिनि, तदेव। शकटस्य उपरि उपविश्य किमपि वेदान्ततत्त्वम् उपदिशति। न जाने भगिनि, यतः कदाचित् किं भवति, व्याख्यानेऽपि न भवति तस्य विषये। प्रायः एवमपि एकः मुनिः स्यात् यस्य गोत्रोद्भवः इति। रैग्वर् चेत् एषः वा जानश्रुतेः उपदेशं करोति, जानश्रुति रैभ्य सम्भाषणं तदा अस्ति, तदेव रैभ्य इत्येव अस्ति, अतः प्रायः स्यात् कोऽपि अन्यः। अस्तु अस्तु भगिनि, बहु सम्यक् अस्ति। कदाचित् मम एवं भवति, अत्यन्त व्याकरणदोषविषये वा, अथवा कथं धातुः निष्पन्नः, पदं निष्पन्नं, तद्विषये मम मनः अधिकं न गच्छति। अहं तु नाटकं यथावत् अनुभवामि, तस्य रसास्वादं करोमि। अतः यदा केचन पृच्छन्ति तादृशप्रश्नान्, अहं चिन्तयामि, किम् एतदेव अतीव मुख्यं वा, एतस्य वाक्यं तत् सत्यं न, मम किमपि व्याकरणविषये तेषां श्रद्धा अधिका भवति, बहु भवेदेव। व्याकरणं विना भाषायाः इदानीं व्याख्यानं विना वयं काव्यानाम् अवगमनं कथं कुर्मः? ते कथं पदं निष्पन्नम् एवं सर्वं दर्शयन्ति, तद् अत्यावश्यकं। किन्तु instead of dissecting too much, whether it is this tense, that tense, this jnanam atyavashyakam, anivaryameva, but my mind doesn't go too much into that aspect. Padasya artham anivaryameva. If somebody asks the meaning of some word, definitely that is welcome. No, my opinion, I am telling, too much this dhatu, that pratyaya, finally what that sentence itself will be, the expression itself will be beautiful, isn't it? राजाजी महोदयः एवं पदच्छेदम् एवं सर्वं कृत्वा सम्पूर्ण काव्यरसं वयं नाशयामः इति लिखितवान् अस्ति। न, पर यदि व्याकरण one काव्य, I feel it's a must. पदपरिचय सर्वं कृत्वा एकस्य अभ्यासम्, अध्ययनं करणीयं। Then later
you forget about all that, you enjoy it as it is. आम् लोको भिन्नरुचिः इति यथा उक्तवती तथैव भिन्न एकैकस्यापि एकैकविषयेषु रुचिः अस्ति, अतः अत्र तत्रापि दोषः नास्ति. अस्मिन् नाटके अयम् एतदयं पुनः एवम् एतादृशवाक्यानि बहु रुचिकराणि. The phrase itself is so beautiful. आम् आम् लैक् लघु एतद् पञ्च डैलाग् इव. And it shows how this Samskrita in those days, very casual talk. No, not much of a formality. Vidushaka Raja or that Cheti Padmavati Vasavadata. So Samskritam Vyavahara Bhasha Asiditi Vaktum Yatha Vayam Asmakam Prantiya Bhasha Sukurmaha सहजतया अत्यंत सहजतया तथैव अत्रापि सन्ति तादृशवाक्यानि, तदेव अत्यंत एषः महाराजः चाक्लेट् हीरो इति वदामः किल इदानीं. युद्धं न इच्छति, युद्धं कृतवान् भगिनी सः, अतः इदानीं पुनः प्राप्तवान् राज्यं. युद्धं कृतवान् सः, धीरः अपि, केवलं विषयासक्तः न. तत्र श्रद्धा अधिका नास्ति किल. न कदाचित् भवति खलु, तदपि महाराजस्यापि दाम्पत्यजीवनमपि एवं भवेत् इति. न एषः वीणावादने तादृश ललितकलासु एषः धीरललितः. धीर इस् कामन् फॉर ऑल टाइप्स ऑफ नायकास्. धीर उदात्तः, धीर उद्धतः, धीर ललितः, धीर शान्तः, तथा अस्ति नायकेषु विभिन्नता अस्ति. एषः धीरललितः. इदानीं कृष्णः अस्ति. कृष्णस्य पात्रं यदा चिन्तयामः, सः वेणुवादने निपुणः, सः चतुष्षष्टिकलायां सः निष्णातः इत्यपि वयं शृणुमः सान्दीपनि गुरुकुले. एवं भिन्न भिन्न नायकाः भवन्ति. अस्माकम् उदयनः धीरललितः. अस्तु, तत्र समापयामः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. शुभरात्रिः. धन्यवादाः. अग्रिम सोमवासरे पुनर्मिलामः.